अस्य श्रीबुध अष्टोत्तरशतनाममन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। ध्यानम् पीताम्बरधरं देवं पीतमाल्यानुलेपनम् खड्गचर्मधरं पाणिं गदापाणिं चतुर्भुजं मेरुं प्रदक्षिणीकृत्य सर्वसिद्धिप्रदायकम् एवं ध्यात्वा जपे नित्यं बुधग्रहं महत्तरम्। बुधः सौम्य सौम्यचित्तः शुभप्रदः शुभाननः दृढव्रत दृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचा श्रेयसाम्पतिरव्ययः सोमजः सुखदः श्रीमान् सोमवंशप्रदीपकः वेदविद् वेदतत्त्वज्ञो वेदान्तज्ञानभास्करः विद्याविद् वाक्पतिर्वक्ता विबुधो विबुधप्रियः विगतान्तर्भयपूर्णो विशुद्धज्ञानविग्रहः ओषधीनां पतिः श्रीमान् उदाराशय उत्तमः लोकबन्धुः सुहृन्मन्त्री लोकरक्षणतत्परः परोपकारनिरतः पावनपुण्यदायकः शान्तः शमदमोपेतः सर्वकष्टनिवारकः सर्वपापप्रशमनः सर्वरोगहरोहरः मृगवाग मधुरभाषी महातेजा महोदयः महामना महाबुद्धिः महाबलपराक्रमः सिंहाधिपः सिंहगामी सर्वशास्त्रविशारदः अतिगम्भीरचातुर्यः सर्ववित् सर्वदायकः अनन्तः शाश्वतः शुद्धः सर्वलोकमनोरथः दिव्याम्बरधरो धीमान् दिव्यभूषणभूषितः सामगानप्रियो नित्यः सात्विकः सत्यवाचकः यज्ञविद्यज्ञभोक्ता च यज्ञविद्याविशारदः बृहस्पतिप्रियः श्रीमान् बहुश्रुतगुणान्वितः विष्णुभक्तो विष्णुवेद्यो विष्णुपूजापरायणः प्रसन्नवदनः पद्मनाभप्रियकरप्रभुः अजेयः सत्यसन्धश्च प्रसन्नः सर्वसिद्धिदः इति श्रीबुध अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।